दूरमुदैति दैवं तदो सुप्तस्य तथैवैति दूरं ज्योतिखाञ्ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। ॐ विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य श्रीब्रह्मणो द्वितीये प्रवर्धे श्रीश्वेतवाराहकल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्यावर्तैकदेशान्तर्गत सौराष्ट्रप्रदेशे गोमत्याः पश्चिमदिग्भागे अमरेली मण्डलान्तर्गत तथास्तु विद्यापीठप्राङ्गणे प्रेममन्दिरसमीपे यज्ञमण्डपस्थिते विक्रम संवत 2081 एवं 2140 47 प्रभादिषष्ठि संवत्सराणां मध्ये वर्तमाने सिद्धार्थनाम्नि संवत्सरे श्रीरवे उत्तरायणे वर्षाऋतौ महामाङ्गल्यफलप्रदमासोत्तमे मासे आषाढमासे कृष्णपक्षे द्वादश्यां तिथौ वारादिश्रेष्ठः अद्य भौमवासरे शुभ काश्यपगोत्रोत्पन्नः मेहमदाबाद इति शुभस्थानस्थितवत श्रीमान हितभाई महेशभाई भट्ट तस्य शुभ विदेशगमनयात्रा सुचारुरीत्या भवेत् इति शुभमनोकामनया एभिर्ब्राह्मणैः वा ऋषिकुमारैः सहायेन मिलित्वा नित्य वैश्वदेवकर्म तथा च श्रीमद्भागवत महापुराणस्य कोऽपि एकाध्यायस्य यागाख्यं कर्माहं करिष्ये तन्मे मनः शिवसङ्कल्पमस्तु।